यक्षाय कुबेराय वैश्रवणा धनधान्या्यापत धनधान्य समृद्धि मे दी दापय स्वाहा ओं श्री वित्तेश्वराय नमः ॐ ह्रीं श्रीं क्रीं श्रीं कुबेराय अष्टलक्ष्मी मम गृहे धनं पुरय पुरय नमः ॐ सतनमो आदेश को आदेश ॐ गुरुजी ॐ सोऽहम् आकाशडिम्बि वाताल कूढी धरति कादुल् आकाश का चौरासी आकाशकादो नवनाथ चौरासिद्धो ने बैठकर भंडार किया चढ़े डिब्बे उत्तरे रिद्धि सिद्धि किलि पिलि शिर जटा मार्ग उपदेश शिवमुखो ध्यावे शक्तिमुख जावे शक्तिमुख आवे शिवमुख जावे हात खड्गतूतिकी माला जाप जपे श्रीसूर्यावाला ऋद्धिपुरे हरधृतिपुरे गणेश ब्रह्मा माजापुरे महाकाली हीरापुरे हिजलाजा नवखण्ड मे ज्योत जगाये वृद्धि लावो भण्डारि भाजे वृद्धिकुण्डे सदाशिव का जटा वे माता सिता सतवन्ति सत्य झूटे हृदि घुण्डे पार्वतीका कमलकुञ्जन टूटे हृदि घुण्डे देवसाखी इतना कुबेर भाण्डारी गायत्री जापसम्पूर्णा भयानाथजी आदेश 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 ॐ यक्षराजाय विद्महे अलकाधीशाय धीमहि तन्नः कुबेरप्रचोदयात् ॐ यक्षाय कुबेराय वैश्रवणाय धनधान्याधिपतये धनधान्यादिसमृद्धिं मे देहि दापय स्वाहा ॐ यक्षाय कुबेराय वै श्रवणाय धनधान्याधिपतये धनधान्यादिसंवृद्धिं मे देहि दापय स्वाहा श्रीसुवर्णवृष्टिं कुरु मे गृहे श्रीकुबेरा महालक्ष्मी हरिप्रिया पद्मायै नमः राजाधिराजाय प्रसय्य साहिने नमो वयं वै श्रवणाय कुर्महे रमेकामानकामकामाय वैहं कामेश्वरो वै श्रवणो दधातु कुबे राजाय वै श्रवणाय महाराजाय नमः देवेश देवे मर्तलोके हितेच्छया पूजयामि विधानेन सुमुखो भव मनुजबाह्यविमानवरस्तुतं गरुडरत्ननिभं निधिनायकं शिवसखं मुकटाधिभूषितं वररुचिन्तममुपासमहे सदा श्रीकुबेराय नमः